హనుమన్మంత్రముక్షేపత ప్రవక్ష్యామి శృణున్యమన పురా కాంభోజనగర జవనాశ్వతి శ్రు బ్రామణో జటిలో నిత్యం శివపూజా పరాయ उपवासमिषेणैव मोहयामासलौकिका शक्तिक्षेत्रं समागम्य चो वासबहुवत्सरम् अर्पितं कुसुमं चापि पञ्चगव्यफलानि च केनापि नैव भोज्यानि तानि कूपे व्यनिक्षिपत् षण्मासं सत्पलानी क्षीराजमधुसेवकः अपस्मारी समजनि तस्मिन् जन्मनि सद्विजः तेनार्पितं तु यद्वस्तु तद्दिव्यं वस्तु भक्षयेत् यः सत्यञ्जेत् प्रसादन्त मपस्मारे सजायते एवं गते बहुदिने ब्रह्मर्षिगाधिनन्दनं प्रणम्य स्वस्य वृत्तान्तं स्वदेहस्थितिमेव च विज्ञापयामास तदा यवानास्वदिदोत्तमः श्रुत्वा द्विजस्य वृत्तान्त मशेषञ्च तपोनिधिः दयार्घ्रमानसो भूत्वा विश्वामित्रो महामुनिः जात्वा चोपदिशास्मै सुन्दरं हनुमन् मम अस्य श्रीसुन्दरहनुमन्महामन्त्रस्य वाल्मीकि ऋषिः अनुष्टुप्छन्दः श्री आञ्जनीयो देवता मारुतात्मज इति बीजम् अञ्जनासूनुवायुपुत्रेति कीलकं मम सर्वारिष्टनिवारणार्थं जपे विनियोगः बालार्कायुततेजसं त्रिभुवनप्रक्षोभकं सुन्दरं सुग्रीवादिसमस्तवानरगणै संसेव्यपादाम्बुजं वादेनैव समस्तराक्षसगणान् संसे सन्त्रासयं तं प्रभु श्रीमद् ध्यायामि वातात्मजं खड्गं खड्वाङ्गशैलद्रुमपरशुगदा पुस्तकं शङ्खचक्रे पाशं पद्मं त्रिशूलं हलमुसलटान्तङ्कशक्षमालाः दण्डाही कुन्तघण्टाभयकुलिशवरान् पट्टसं चापबाणौ केडं मुष्टिं पलं वा नमरुमपि भजे बिव्रतं वायुसूनु वायुपुत्रो महाबलः कपीन्द्रपिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरः सीताशोकविनाशकः अक्षहंता रामसखो रामकार्यदुरन्धरः महौषधिगिरेर्हारी वानरप्राणदायकः वारीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधः कदलीवनसंहृतः ऊर्ध्वरेता महासत्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृज्यपतां नरः शिवज्ञानपरो नित्यं शिवपूजापरायणः सप्तविंशतिसङ्ख्याका नेचानि श्रीहनूमतः पटान्नामन्यसौ विप्रो नियमेनाप्यतेन्द्रितः तेन शान्तिसमभव दीपस्मारस्य धीमतः बहुकालं हनुमन्तं ध्यानं कुर्वन् प्रपूजयन् यवनाश्वो महाविप्रः श्लाघ्ये काम्बोजपट्टने पुत्रमित्रकलत्रादिः परिचारकबन्धुभिः का इह भुक्त्वा किलान् भोग पूज्यपुण्यफलार्जितान् आञ्जनेयप्रभावेन புராமீாந்திரமும்பிரி சே புரா காம்போஜனே யவனஸ்வதிமணோ ஜட்டிலோ நம் சிவபூஜா பராண उपवासमिषेणैव मोहयामासलौकिका शक्तिक्षेत्रं समागम्य चोवासबहुवत्सरम् अर्पितं कुसुमं चापि पञ्चगव्यफलानि च केनापि नैव भोज्यानि तानि कूपे व्यनिक्षिपत् षण्मासं सत्पलानी क्षीराज्यमधुसेवकः अपस्मारी समजनि तस्मिन् जन्मनि सद्विजः तेनार्पितं तु यद्वस्तु तद्दिव्यं वस्तु भक्षयेत् यः सत्यञ्जेत् प्रसादन्त मपस्मारे सजायते एवं गते बहुदिने ब्रह्मर्षिगाधिनन्दनं प्रणम्य स्वस्य वृत्तान्तं स्वदेहस्थितिमेव च विज्ञापयामास तदा यवानास्वदिदोत्तमः श्रुत्वा द्विजस्य वृत्तान्त मशेषञ्च तपोनिधिः दयार्धमानसो भूत्वा विश्वामित्रो महामुनिः जात्वा चोपदिशास्मै सुन्दरं हनुमन् मम अस्य श्रीसुन्दरहनुमन्महामन्त्रस्य वाल्मीकिऋषिः अनुष्टुप्छन्दः श्री आञ्जनीयो देवता मारुतात्मज इति बीजम् अञ्जनासूनुवायुपुत्रेति कीलकं मम सर्वारिष्टनिवारणार्थं जपे विनियोगः बालार्कायुततेजसं त्रिभुवनप्रक्षोभकं सुन्दरं सुग्रीवादिसमस्तवानरगणै संसेव्यपादाम्बुजं वादेनैव समस्तराक्षसगणान् सन्त्रासयं तं प्रभु श्रीमद्रामपदाम्बुजस्मृतिरतं ध्यायामि वातात्मजम् खड्गं खड्वाङ्गशैलद्रुमपरशुगदा पुस्तकं शङ्खचक्रे पाशं पद्मं त्रिशूलं हलमुसलटान्तङ्कशक्षमालाः दण्डा हि कुन्तघण्टाभयकुलिशवरान्पट्टसं चापबाणौ केटौ मुष्टिं पलं वा न मरुमपि भजे बिव्रतं वायुसूनु वायुपुत्रो महाबलः कपीन्द्रपिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरः सीतासोकविनाशकः अक्षहंता रामसखो रामकार्यदुरन्धरः बहौषधिगिरिर्हारी वानरप्राणदायकः वारीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधः कदलीवनसंमृतः पूर्ध्वरेता महासत्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृज्यपतां नरः शिवज्ञानपरो नित्यं शिवपूजापरायणः सप्तविंशतिसङ्ख्याका नेचानि श्रीहनुमतः पटान्नामन्यसौ विप्रो नियमेनाप्यतेन्द्रितः तेन शान्तिसमभव दीपस्मारस्य धीमतः बहुकालं हनुमन्तं ध्यानं कुर्वन् प्रपूजयन् यवनाश्वो महाविप्रः श्लाघ्ये काम्बोजपट्टने पुत्रमित्रकलत्रादिः परिचारकबन्धुभिः इह भुक्त्वा किलान् भोगा पूज्य पुण्यफलार्जितान् आञ्जनेयप्रभावेन వాల్మీకినా ప్రోక్త హనుమన్మంత్రముత్తమం సంక్షేపత ప్రవక్ష్యామి శృణున ముంభోజనగరే యవనాశ్వతి శ్రుత బ్రాహ్మణో జిలో నిం శివపూజా పరాయ उपवासमिषेणैव मोहयामासलौकिका शक्तिक्षेत्रं समागम्य चोवासबहुवत्सरम् अर्पितं कुसुमं चापि पञ्चगव्यफलानि च केनापि नैव भोज्यानि तानि कूपे व्यनिक्षिपत् षण्मासं सत्पलानी क्षीराज्यमधुसेवकः अपस्मारी समजनि तस्मिन् जन्मनि सद्विजः तेनार्पितं तु यद्वस्तु तद्दिव्यं वस्तु भक्षयेत् यः सत्यञ्जेत् प्रसादन्त मपस्मारे सजायते एवं गते बहुदिने ब्रह्मर्षिगाधिनन्दनं प्रणम्य स्वस्य वृत्तान्तं स्वदेहस्थितिमेव च विज्ञापयामास तदा यवानास्वदिदोत्तमः श्रुत्वा द्विजस्य वृत्तान्त मशेषञ्च तपोनिधिः दयार्घमानसो भूत्वा विश्वामित्रो महामुनिः जात्वा चोपदिशास्मै सुन्दरं हनुमन् मम अस्य श्रीसुन्दरहनुमन्महामन्त्रस्य वाल्मीकि ऋषिः छन्दः श्री आञ्जनीयो देवता मारुतात्मज इति बीजम् अञ्जनासूनुवायुपुत्रेति कीलकं मम सर्वारिष्टनिवारणार्थं जपे विनियोगः बालार्कायुततेजसं त्रिभुवनप्रक्षोभकं सुन्दरं सुग्रीवादिसमस्तवानरगणै संसेव्यपादाम्बुजं वादेनैव समस्तराक्षसगणान् सन्त्रासयं तं प्रभु श्रीमद्रामपदाम्बुजस्मृतिरतं ध्यायामि वातात्मजम् खड्गं खड्वाङ्गशैलद्रुमपरशुगदा पुस्तकं शङ्खचक्रे पाशं पद्मं त्रिशूलं हलमुसलटान्तङ्कशक्षमालाः दण्डाही पट्टसं चापबाणौ मुष्टिं पलं वा नमरुमपि भजे बिभ्रतं वायुसूनुं वायुपुत्रो महाबलः कपीन्द्रपिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरः सीताशोकविनाशकः अक्षहंता रामसखो रामकार्यदुरन्धरः महौषधिगिरेर्हारी वानरप्राणदायकः वारीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधः कदलीवनसंमृतः ऊर्ध्वरेता महासत्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृज्यपतां नरः शिवज्ञानपरो नित्यं शिवपूजापरायणः सप्तविंशतिसङ्ख्याका नेच्चानि श्रीहनूमतः पटान्नामन्यसौ विप्रो नियमेनाप्यतेन्द्रितः तेन शान्तिसमभव दीपस्मारस्य धीमतः बहुकालं हनुमन्तं ध्यानं कुर्वन् प्रपूजयन् यवनाश्वो महाविप्रः श्लाघ्ये काम्बोजपट्टने पुत्रमित्रकलत्रादिः परिचारकबन्धुभिः इह भुक्त्वा किलान् भोग पूज्यपुण्यफलार्जितान् आञ्जनेयप्रभावेन विष्णुलोकमवाप सः इति श्रीसुन्दरहनुमान् मन्त्रम् सम्पूर्ण